श्रीगुरुभ्यो नमः ॐ श्रीमात्रे नमः हरिः ॐ श्रीरामभुजङ्गस्तोत्रम् यदा वर्णयत्कर्णमूलेन्तकाले शिवो राम रामेति रामेति काश्याम् तदेक परम तारक ब्रह्म भजे हम भजे हम, भजे हम, भजे हम। महारत्नपीठे शुभे कलमूल सुखासीन प्रकाशम सदा जानकीलक्ष्मणोपेतमेकं सदा रामचन्द्रं भजेहं भजेहं क्वणद्रत्नमञ्जीरपादारविन्दं लसन्मेखलाचारु पीताम्बराढ्यम् महारत्नहारोर्लसत्कौस्तुभाङ्गं नदच्छरीमञ्जरी लोलमालं लसच्चन्द्रिकाश्मीरशोणाधराभं समुद्यपतङ्गेन्दुकोटिप्रकाशं नमद्ब्रंहरुद्रादिकोटिरत्न पुरः पुरःप्राञ्जलीनाञ्जनेयादिभक्तान् स्वचिन्मुद्रया भद्रया बोधयन्तं भजेऽहं भजेऽहं सदा रामचन्द्रं त्वदन्यं न मन्येन मन्ये यदा मत्समीपं कृतान्तः समेत्य प्रचण्डप्रकोपैर्भटैर्भीषयेन्मां तदा विष्करोषि त्वदीयं स्वरूपं सदापत्प्रणाशं सकोदण्डबाणम् निजे मानसे मन्दिरे प्रसीद प्रभो रामचन्द्र ससौमित्रेणा कैकयी कै नन्दनेन स्वशक्त्यानुभक्त्या च संसेव्यमाना स्वभक्ताग्रगण्यैः कपिशैर्महीशैरनेकैरनेकैश्च रामप्रसीद नमस्ते नमोऽस्तीश रामप्रसीद प्रसाधिप्रसाधि प्रकाशं प्रभो मा त्वमेवासिदैवं परं मे यदेकं सुचैतन्यमेतत्त्वदन्यं न मन्ये यतो भूदमेयं लोर्व्याधिकार्यं चरं चाचरं च नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यं नमो जानकी जीवितेशाय तुभ्यं नमः पुण्डरीकाय ताक्षाय तुभ्यं नमो भक्तियुक्तानुरक्ताय तुभ्यं नमः पुण्यपुञ्जैकलभ्याय तुभ्यं नमो वेदवेद्याय चाद्याय पुंसे नमः सुन्दरायन्दिरावल्लभाय नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वमात्रे नमो विश्वनेत्रे नमो विश्वजेत्रे नमो विश्वपित्रे नमो विश्वमात्रे नमस्ते नमस्ते समस्त प्रभोग प्रयोग प्रमाण प्रवीण मदीयं मनस्त्वत्पदद्वन्द्वसेवां विधातुं प्रवृत्तं सुचैतन्यसिद्ध्यै शिलापि त्वदङ्घ्रि क्षमासङ्गिरेणु प्रसादाद्धिचैतन्यमाधत्तरामा नरस्त्वत्पदद्वन्द्वसेवाविधाना सुचैतन्यमेतेति किञ्चित्रमत्रा पवित्रं चरित्रं विचित्रं त्वदीयं नराये स्मरास्वक पवित्रं चरित्रं विचित्रं त्वदीयं नराये स्मरन्त्यन्वहं रामचन्द्र भवन्तं भवान्तं भरन्तं भजन्तो लभन्ते कृतान्तं न पश्यन्त्यतो ते सपुण्यस्सगण्यश्शरण्यो ममायं नरो वेदयो देव चूडामणिं त्वां सदाकारमेकं चिदानन्दरूपं मनोवागगम्यं परन्धाम रामा प्रचण्ड प्रतापप्रभावाभिभूत प्रभूतारिवीर प्रभो रामचन्द्र बलन्ते कथं वर्ण्यते यतो बाल्ये यतोखण्डिचण्डीश कोदण्डदण्डं दशग्रीवमुग्रं सपुत्रं समित्रं सरिद्दुर्गमध्यस्थरक्षो गणेशं भवन्तं विना वीरो नरो वा सुरो वामरो वा जयेकस्त्रिलोक्यां सदा राम रामेति रामा सदा निष्यन्दकन्दं पिबन्तं समन्तं सुदन्तं हसन्तं हनुमन्तमन्तर्भजेतं नितान्तं सदा राम रामेति रामामृतं ते सदा राममानन्दनिष्यन्दकन्दम् पिबन्नन्वहं नन्वहं नैव भिरेमि प्रसादाद सादा तवैव हरिः ॐ तत्सत्